सूर्यपुत्र शनिदेव महाराज षोडशोपचार पूजा करिष्ये तदंग कलशराधनं करिष्ये गणपति पूजा करिष्ये पवित्र यज्ञान विशेष यज्ञ पूजा करिष्ये ओम शांति शांति शांति। ఓం శం శనైశ్చరాయ నమః. శనిదేవుని మంత్రము పఠించడం వల్ల శనిదేవుని అనుగ్రహం లభిస్తుందని, శని దోషాలు తొలగిపోతాయని నమ్ముతారు భక్తులు. శనిదేవుణ్ణి ప్రసన్నం చేసుకోవడానికి శనివారం నాడు ఈ మంత్రాలను పఠించడం, ఉచ్చరించడం ఎంతో మంచిది. ప్రేక్షకులకు మా హృదయపూర్వక నమస్కారం, స్వాగతం. మీరు చూస్తున్నట్టు జరిగినది శనిదేవ పూజ. వార్షికంగా ఏర్పాటు చేస్తారు పరమేశ్వరి ఆనంద నిలయం ఆశ్రమం బుక్లీమా సభ్యులందరూ భక్తి భావాలతో ఈ వార్షిక శనిదేవ పూజ ఎంతో ఘనంగా ఏర్పాటు చేసి ఈ విశేషమైన తెలుగు కార్యక్రమం ప్రసారం అవుతున్నది. కలశోదకేన పూజ్య ద్రవ్యాని సంప్రోక్షాత్ దేవ ఆత్మానం చ సంప్రోక్షాత్. ఓం శ్రీ మహాగణాధిపతి ప్రాణ ప్రతిష్టాపన ముహూర్త సుముహూర్తోస్తు. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవినామోపమస్త్రవష్టమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతి ఆనశృణ్వన్ నోతిభిः सीदसादनं. ఓం శ్రీ మహాగణాధిపతయే నమః. ధ్యాయామి ధ్యానం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. ఆవాహయామి ఆవాహనం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. నవరత్నఖచిత స్వర్ణసింహాసనం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. పాదయోః పాద్యం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. హస్తయోరర్ఘ్యం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. ముఖే ఆచమనం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. స్నాపయామి స్నానం సమర్పయామి. ఓం ఆపోహిష్ఠామయో భువస్థానః ఊర్జే దధాతన మహేరణాయ చక్షసే యో వశివతమో రసస్తస్య భాజయతే హనః ఊషతీరివ మాతరః తస్మా అరంగ్య మామవో యస్య అక్షయాయ జిన్వద ఆపో జనయదాశనః. ఓం శ్రీ మహాగణాధిపతయే నమః. శుద్ధోదక స్నానం సమర్పయామి. ఓం అభివస్త్రాస్వసనానృషభేదే నుస్సూదగాః పూయమానః అభిచంద్రభరతవేనో హిరణ్య భ్యాస్వామ్రధినో దేవ సోమ. ఓం శ్రీ మహాగణాధిపతయే నమః. వస్త్రయుగ్మం సమర్పయామి. ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతిర్యత్సహజం పురస్తాత్ ఆయుష్యమగ్రయం ప్రతిముంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. ఓం శ్రీ మహాగణాధిపతయే నమః. యజ్ఞోపవీతం సమర్పయామి. ఓం గంధద్వారాం దురదర్శాం నిత్యం పుష్టాం కరిషిణీం ఈశ్వరీగుం సర్వభూతానాం
तामिहोपवये श्रियम् ॐ श्रीमहागणाधिपतये नमः दिव्यश्रीचन्दनं समर्पयामि हरिद्रकुङ्कुमं समर्पयामि ॐ आयने ते परायणे दूर्वरोहं तो पुष्पिनिः हृदाश्च पुण्डरीकानि समुद्रस्य गृह इमे ॐ श्रीमहागणाधिपतये नमः अक्षतान् समर्पयामि दूर्वाक्षतैः पुष्पैश्च पूजयामि ॐ सुमुखाय ॐ एकदन्ताय ॐ कपिलाय ॐ गजकर्णकाय ॐ लंबोदराय ॐ विकटाय ॐ विघ्नराजाय ॐ गणाधिपाय ॐ धूमकेतवे ॐ गणाध्यक्षाय ॐ फालचन्द्राय ॐ गजाननाय ॐ वक्रतुण्डाय ॐ शूर्पकर्णाय ॐ हिरम्भाय ॐ स्कन्दपूर्वजाय ॐ सर्वसिद्धिप्रदायकाय ॐ श्रीमहागणाधिपतये नमः षोडशनाम पूजां समर्पयामि ॐ वनस्पत्युद्भवे दिव्येन नागं दयसु संयुतः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् ॐ श्रीमहागणाधिपतये नमः धूपमाग्रापयामि ॐ साज्यं त्रिवर्ति संयुक्तं वनिनायोजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यतिमेरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरात् दिव्यज्योति नमोऽस्तु ते ॐ श्रीमहागणाधिपतये नमः साक्षाद्दीपं दर्शयामि धूपदीपनन्तरं शुद्धाचमन्यं समर्पयामि गणपति बप्पा मोरया मूर्ति मोरया ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ सत्यं त्वर्थेन परिषिञ्चामि ॐ अमृतमस्तु अमृतोपस्तरनमसि ॐ प्राणाय स्वाहा ॐ अपनाय स्वाहा ॐ व्यनाय स्वाहा ॐ उदनाय स्वाहा ॐ समनाय स्वाहा ॐ अमृतापिधानमसि उत्तरपोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाचमन्यं समर्पयामि ॐ हिरण्यपात्रं मधुपूर्णं दधाति माधव्यो सानिति एकदा ब्रह्मण उपहरति एकदैवा यजमान आयुस्तेजो दधाति ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे
भावं भवानी सहितं नमामि भावं भवानी सहितं नमामि भावं भवानी सहितं नमामि ओम श्री महागणाधिपतये नमः कर्पूर निराजनं दर्शयामि निराजनानन्तरं शुद्धाचमन्यं समर्पयामि ओम सुमुखश्चैकदन्तश्च कपिलो गजाकर्णकः लंबोदरस्तविकतो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचंद्रो गजाननः वक्रतुण्डशूर्पकर्णो हिरण्यस्कन्धपूर्वजः षोडशैतानि नामनीयः प्रतिष्ठृणुयादपि विद्यारम्भे विवाहे च प्रवेशनिर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते ओम श्री महागणाधिपतये नमः दिव्य सुवर्ण मंत्र पुष्पं समर्पयामि ओम यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिणा पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसंभव त्राहि मां कृपय देव शरणागत वत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिप ओम श्री महागणाधिपतये नमः आत्मा प्रदक्षिणा नमस्कारान् समर्पयामि ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोधराय सकलाय जगद्दिताय नगणनाय श्रुति यज्ञ विभूषिताय गौरी सुताय गणनाथ नमो नमस्ते ओम भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय सुबदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते ओम नमस्ते ब्रह्मारूपाय विष्णुरूपाय ते नमः नमस्ते रुद्ररूपाय करीरूपाय ते नमः विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे भक्त प्रियाय देवाय नमस्तुभ्यं विनायक ओम श्री महागणाधिपतये नमः प्रार्थना पूर्वकं नमस्कारान् समर्पयामि ओम शांति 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 गणपति बप्पा मोरया मूर्ति मोरया ओम शं शनीश्वराय ओम शं शनीश्वराय ओम शं शनीश्वराय ओम शं शनीश्वराय ओम
शनीश्वराय ॐ शं शनीश्वराय ॐ शं शनीश्वराय ॐ शं शनीश्वराय अस्य श्री शनिश्चर कवच दैत्याच मंत्र कवच व्रते कश्यप ऋषिः अनादुतस्तन्तो शनीश्वरो देवता शां बीजं ॐ शक्तिः कीलकां शनीश्वर वेदाज्ञरतो जप विनयोगः ॐ शामङ्गुष्ठाभ्यां नमः ॐ श्रीं तिर्जिनीभ्यां नमः ॐ शों मध्यमाभ्यां नमः ॐ श्रीं अनामिकाभ्यां नमः ॐ शों कनष्टिकाभ्यां नमः ॐ सहकरतल वृष्टाभ्यां नमः ॐ हृदयाय नमः ॐ नीलछत्र नित्याय निर्गुणाय गुणात्मने निरायाय नविन्दवे मण्डितमायते नमः दीनाय दिष्टिदेहाय दीनास्तहरानरायते दैष्टत शकराददानत जनगम्यातने नमः क्रोधाय क्रोयज्येष्ठाय काय क्रोधाय ते च कलत्र पुत्र क्षेत्रकर्दाय नमो नमः हरिनिष्ठ भक्ताय परिधीन हरियाय च भक्तनख मनोभिरष्टे नमो नमः शनीश्वरायश्च नामानेदं कृताश्च पितादने शनिश्च नाम पदं भवश्च भवभे ॐ शं शनाय नमः ॐ श्री छायपुत्राय नमः ॐ श्री सूर्यपुत्राय नमः ध्यायामि ध्यानं समर्पयामि ॐ चतुर्भुजं शनिदेवं चतुर्विधा कृपाकं परदका भीमदृष्टं चारिलिंगाय भवशानिते ॐ शं शनीश्वराय नमः ॐ छायपुत्राय नमः ॐ सूर्यपुत्राय नमः आवाहयामि आवाहनं समर्पयामि ॐ नीलमल्यानुलेच नीलारत्नाचेदम्बगं ज्वलारिता मुकुटां भरदा विलारत्ये धनानिते ॐ शं शनीश्वराय नमः ॐ छायपुत्राय नमः ॐ सूर्यपुत्राय नमः नवरत्नगच्छित सिंहासनं समर्पयामि ॐ एतावानस्य महिमा अतो जायकुंशपूरुषः पादो च विश्वभूतानि त्रिपादस्य भृतन्दिवे ॐ श्री शनि सर्वदेवानां अधिक सर्वकामद पाद्यं गृहाण देवेश मम सौख्यं विवर्धय ॐ शं शनीश्वराय नमः ॐ छायपुत्राय नमः ॐ सूर्यपुत्राय नमः पादयोः पाद्यं समर्पयामि ॐ त्रिपदूर्व उदयपुरुषः पादो शेहद्भवत् पुनः ततो विश्वक्रामत शासनान शने अभि ॐ गंगाजलं मया नीतं सुवर्णकलस्थितम् अर्घ्यं गृहाण भगवान् शनीश्वर कालरूप नमोस्तुते ॐ शं शनीश्वराय नमः हस्तयोः अर्घ्यं समर्पयामि ॐ तस्मात् विराड जायत
जातो अद्यरिच्यत पश्य भूमि मदो पुनः ओम मन्दकिन्यास्तु यद्वारि सर्वपापहरं शुभं तदीयं कल्पितं शनीश्वर सम्यगाब्जं यतां विभो ओम शं शनीश्वराय नमः ओम छायपुत्राय नमः ओम सूर्यपुत्राय नमः मुखे आचमनं समर्पयामि ओम श्री शं शनीश्वराय नमः ओम श्री छायपुत्राय नमः ओम श्री सूर्यपुत्राय नमः स्नापयामि स्नानं समर्पयामि ओम पंचामृतं मया नीतं पयोदरिहृतं मधु शर्करासितं चैव पंचामृतं प्रतिगुह्यताम् ओम श्री शं शनीश्वराय नमः ओम श्री छायपुत्राय नमः ओम श्री सूर्यपुत्राय नमः पंचामृत स्नानं समर्पयामि ओम आपोहिष्टमय भवत्थान उर्देन नादन महेरनाय चक्षसे यो शिवाय धमोरसः भाजयते हनः उषतीरिव मादर तस्मादरङ्गभामवो यक्षश्च शनिदेव देवता ओम श्री शं शनीश्वराय नमः ओम श्री छायपुत्राय नमः ओम श्री सूर्यपुत्राय नमः शुद्धोदक स्नापयामि ओम सप्त्यास्यासन् परिणयः त्रिसप्ता समिराक्रोधाः देवयज्ञधन्वानः अवदं पुरुषं पश्यो ओम सर्वचालन सर्वविचित्र शोधितं केवेशा वस्त्रयुग्मं कमलादतं शनियायतम् ओम शं शनीश्वराय नमः वस्त्रयुग्मं समर्पयामि ओम शं शनीश्वराय ओम शं शनीश्वराय ओम शं शनीश्वराय ओम तं यज्ञमहर्षि प्रोक्षण पुरुषं ध्यातमग्रतः देवदेव अजयन्त साध्य हृदयच्च मे ओम शनिश्चः महाशानं निर्मितं ब्रह्मसूत्रकं गृहाण भगवान् शनिश्चः सर्वेष्टफलदो भव ओम शं शनीश्वराय नमः यज्ञोपवीतं समर्पयामि ओम तस्माद् सर्वहृदः संवृतं हृदश्चाज्यं पश्युगेता चक्रे वायव्यान् आरण्यां ज्ञां यच्छ मे ओम श्री खण्डं चन्दनो दिव्यं गन्धालं सुमनोहरं विलेपनं सुरश्रेष्ठ प्रेत्यरतं शनीश्वरात् गृहात् ओम श्री शं शनीश्वराय नमः गन्धां धारयामि दिव्य श्री चन्दनं हरिद्र कुङ्कुमं समर्पयामि ओम तस्माद् सर्वहृदः ऋतमानिल चन्द्रगदग्गिहे तस्माद् जजापयः ओम हिरण्यहेरुकेयुर ग्रनिमणिकङ्कण्य सुवर्णभूषिणैरुद्धं गृहाण शनीश्वराय ओम शं शनीश्वराय नमः आभरणानि समर्पयामि पुष्पं ओम तस्माद् अजयन्त एके चोभयादतः गावः जग्गिहे तस्माद् अजापयः ओम जयन्ति केरुता चंपकरताग्निते जातिरूपण मालिके बिल्व प्रहलाद तुलसी बिल्वानि पुष्पानि शनीश्वराय ओम गोविंदाय नमः गुरुपो पूजयामि ओम अनघाय नमः जानुनी पूजयामि ओम जनार्दनाय नमः ऊरो पूजयामि ओम इष्टशवसे नमः कटिं पूजयामि
ॐ कुक्षिभवनाय नमः उदरं पूजयामि ॐ शनिश्चराय नमः वक्षस्थलं ॐ पूजयामि शङ्खचक्रगणपाणये नमः पान ॐ पूजयामि महाभववे नमः बाहो पूजयामि ॐ कम्बुकण्ठाय नमः कण्ठ ॐ पूजयामि कुण्डलनन्ताय नमः दान्ता ॐ सूर्यचन्द्रादिनारिणे नमः नेत्रे वरदानि मौक्तिकाय नमः नासिका ॐ सहस्रशिरसे नमः शिरः ॐ शेषं शनेश्वराय नमः सर्वाणि अङ्गानि पूजयामि ॐ शनिश्चराय ॐ शरण्याय ॐ शान्ताय ॐ काकवाहनाय ॐ वरेण्याय ॐ अर्काये ॐ छायसुताय ॐ वन्द्याय ॐ मन्दाय ॐ मन्दगतये ॐ प्रभवे ॐ कालाय ॐ कालप्रभाय ॐ वरदाय ॐ कलिमित्राय ॐ सर्वभीष्टप्रदायिने ॐ तिलपुष्टप्रियाय ॐ तैलाभिषेकप्रीतिमानसाय ॐ तैलदीपप्रशानात्मने ॐ तेजसाय ॐ तेजसान्निधये ॐ प्रत्यजामुखाय ॐ खड्गबनहस्ताय ॐ अन्नघाय ॐ कश्यपगोत्रजाय ॐ तमोगुणाय ॐ चापहस्ताय ॐ तिलन्नप्रीतिमनसाय ॐ अदोदृष्टये ॐ अवाचिनाय ॐ अप्रामेयाय ॐ अनवमाय ॐ अध्यगनस्तुताय ॐ दयानिधये ॐ दमायुताय ॐ द्रुधया ॐ दशरथप्रियाय ॐ नीलाम्बराय ॐ नीलमल्याय ॐ नियताय ॐ नीलभूषणाय ॐ केचराय ॐ कट्वंगिने ॐ वरयुधाधराय ॐ वराय ॐ धर्मराजनुजाय ॐ धर्मिणे ॐ वज्रकारमण्डलाय ॐ आदित्यपश्चिमे स्थानाय ॐ त्रिवाकोपाय ॐ कृशार भोजनप्रियाय ॐ वेङ्कटेशार्चन नन्दिने ॐ विद्याय ॐ प्रजापत्यधिदेवताय ॐ केन्द्रधिपत्य सुभदाय ॐ केन्द्रधितिभयकराय ॐ स्थिरस्थिति शुभाय ॐ स्थित भाव विनाशकृते ॐ अष्टमस्थित्यायु रधि शुभदाय ॐ योगकारकाय ॐ त्रिधाय स्थिति शुभाय ॐ दैननाशकराय ॐ त्रिगुणवर्जिताय ॐ अविद्यामूलनाशाय ॐ आयुष्यकरानाय ॐ दण्डदनपहर सविते ॐ समाय ॐ सप्तमदृष्टये ॐ
त्रेधशास्त्र नवीक्षकाय नमः ओम नक्षत्र रूपिणे नमः ओम नयनाष्टतिताभीष्टनाशनाय नमः ओम आयुष्कराकताभ्यताय ओम इष्णयुशान्तन देहवते ओम निश्चलाय ओम विष्णुपुराण प्रथम प्रियाय ओम प्रेणयान प्रियाय ओम नित्याय ओम शेषजन वन्द्याय ओम चरस्थिर संभवाय ओम दामि संग्रो प्रपूजिताय ओम वितरोग भयाय चराय अष्टोत्तर शतनाम वल्ली समर्पयामि। ओम ब्रह्मणस्य मुखमासे बाहुराजन्यकृतः ओरुक्तनस्त वैष्णवः पद्यागं शुदो अजायत दीपं कञ्चन प्रस्तार्तं नवो घोरसारिगम् आदित्य महादत्तं शनिश्चर गजारतायिते ओम शं शनीश्वराय नमः। साक्षात् दीपं दर्शयामि धूपदीपनान्तरं शुदाचमन्यं समर्पयामि। एक बार प्रेम से बोलिए शनिदेव महाराज की, शनिदेव महाराज की, शनिदेव महाराज की। कर्पूर गौरम करुणावतारम समसार सारम भुजगेन्द्रहारं सदा सन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। ओम शं शनीश्वराय नमः ओम छायापुत्राय नमः ओम सूर्यपुत्राय नमः। कर्पूरमंगलनीराजनं समर्पयामि नीराजनं तदनन्तरं शुदाचमन्यं समर्पयामि। श्री शनिदेव महाराज की, श्री शनिदेव महाराज की, श्री शनिदेव महाराज की। मंत्र पुष्पो ओम दाता पुरस्ताद्यमुरजहारा शक्रः प्रविद्वान् परिषष्टतस्रः तमेयं विद्रनमृत इह भवति नान्यपन्थायनाय विद्यते। ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमानित्यं विश्वनारायण गुंहरे विश्वमेदगं पुरुषस्तद्विष्णमुपजीवते पतिं विश्वस्याशमीश्वतगं शाश्वतगं शिवमच्युतं नारायणं महागेयं नारात्मनारायणं नारायण परो ज्योतिरात्मनारायण परः नारायण परब्रह्मतत्त्वं नारायण परः नारायण परो ध्यानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृष्टते श्रूयते विव अन्तर्भविष्यत् तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमवगं कविगुं समुद्रेन्तं विश्वसम्भुवं पद्मकोशप्रतिकाशकं हृदयं चाप्यधोमुखम् अधोविश्चत्यान्तिनप्यामपरिजिष्टते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्तकं शिलवस्तुरं तश्च कोशसन्निधौ तस्यान्तिसूक्ष्मशिगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महीनग्
विश्वाचित् विश्वतोमुखः शोकभोग विजयान्तिष्णहारमजरकविः दीर्घगूर्धमहिषाय दास्याय सन्तत सन्तमतितं देवमापादतलमस्तकः तस्य मध्ये महिषिखा अनियोज्य व्यावस्थितः नीलतो यतमद्युल्ल विद्युल्लेखिवभास्वर नीवरा सुप्तवातवी सीतवस्तत्तनोपमा तस्यात् शिखया मध्ये तरात्मव्यावस्थितः ॐ शिव ॐ सहरिषेन्द्रो सोऽक्षर परमाश्वरा योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रवा अपं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद अग्निभा अपमायतनो यो अग्निरायतनं वेद आपव अग्निरायतनो य एवं वेद वायुर्व अपमायतनो यो वायुर्वरायतनं वेद आपो वै वायुरायतनो य एवं वेद असौ वै तपन्नमपमायतनो यो मुष्यतपद आयतनं वेद आपो व अमुष्यतपद आयतनो य एवं वेद चन्द्रवा अपमायतनो यश्चन्द्रमायतनं वेद आपो वै चन्द्रमायतनो य एवं वेद पर्जन्यो वा अपमायतनो पर्जन्यस्य मायतनं वेद आपो वै पर्जन्यस्य मायतनो य एवं वेद संवत्सरो वा अपमायतनो यो संवत्सरमायतनं वेद आपो वै संवत्सरमायतनो य एवं वेद योऽप्सुमा प्रतिष्ठिता वेदपतिष्ठति किं तद्विष्णुबलमहो कालिप्तिकिं परायणम् एके रजस्तदेव रेजति रोदसी गुदे ॐ तब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्पुरो नमः ॐ अन्तिराष्टिभूतेषु गृहाय विष्णुमूर्तिषु तं यज्ञष्टं वष्कारस्तमिन्द्रस्तं रुद्रस्तं विष्णुस्तं ब्रह्मस्तं प्रजापतिः तं तपा अपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वराप ॐ ईशान सर्वविद्यानां ईशान सर्वभूतानां ब्रह्मनिर्प्रतिभ्रमणोऽधिपतिभ्रमशिवो मे अस्तु सदाशिवो ॐ तस्विष्णुपरमापदक सदा पश्यति सूर्यः ॐ श्री छायपुत्राय नमः
नमः ओम श्री सूर्यपुत्राय नमः हृदय मंत्र पुष्पं समर्पयामि ओम यानि कानि च पापानि जन्मांतर कृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिणा पदे पदे पापोऽहं पापकर्माहं पापात्म पापसंभवः त्राहि मां कृपया देव शरणागत वत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष शनीश्वरः ओम शं शनीश्वराय नमः ओम छायपुत्राय नमः ओम सूर्यपुत्राय नमः आत्म प्रदक्षिण नमस्कारान् समर्पयामि पुनः पूजाम् ओम शं शनीश्वराय नमः छत्रमाच्छादयामि ओम श्री शं शनीश्वराय नमः चामरं बीजयामि ओम शं शनीश्वराय नमः गजानारोहयामि समस्त राजोपचार शुद्धोपचार भक्तोपचार पूजां समर्पयामि अनयध्यायनादि षोडशोपचार पूजाय च भगवान् सद्मात्मिके श्री शं शनीश्वराय नमः सुप्रीतो सुप्रसन्नो वरदो भवतु उत्तशुभकर्ण विघ्नमस्तुते ममन्तु प्रमन्तो उत्तशुभकर्ण विघ्नमस्तुते ओम श्री शं शनीश्वराय नमः प्रसादं शिरसा गृह्णामि ओम शान्तिः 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 श्री शनिदेव महाराज की श्री शनिदेव महाराज की श्री शनिदेव महाराज की Sachidana
శని దేవుడు హిందూ మతంలో ఒక ముఖ్యమైన దేవుడు అంటారు. ఇతన్ని శనీశ్వరుడు అని కూడా పిలుస్తారు. శని దేవుడు న్యాయానికి, కర్మకు ప్రతీతి. అతను చేసిన కర్మల ఆధారంగా వ్యక్తులకు ఫలితాలను ఇస్తాడని నమ్ముతారు. శనిదేవుడు సూర్య భగవానుని కుమారుడు, ఇంకా ఛాయాదేవి కుమారుడు. इदं अग्नये जातवेदसे इदन्नमम ॐ समिधाग्निद्वश्यता गुरुतेन बोधयतातिथेम् अस्मिन् हव्यजुहोतनः स्वाहा इदं अग्नये इदन्नमम ॐ सुसमिधाय शोचिसे कृतं तीव्रं जुहोतनः अग्नये जातवेदसे स्वाहा इदं अग्नये जातवेदसे इदन्नमम ॐ तन्त्वा समिद्धेन वीरो घृतेन वर्धयामसि बृहश्चोचाविष्ठय स्वाहा इदं अग्नये अंगिरिसे इदन्नमम ॐ अनुमते नुमन्यस्व इति पश्चिमे ॐ सरस्वते नुमन्यस्व इति उत्तरे ॐ देव सवितः प्रश्व यज्ञं प्रश्वयजं प्रतिभाव्य दिव्यो गन्धर्वः केतपुकेत पुनातु वाचस्पति वाचनः स्वदतु प्रजापतये स्वाहा इदं प्रजापतये इदं नमः ॐ इन्द्राय स्वाहा इदं इन्द्राय इदं नमः ॐ अग्नये स्वाहा इदं अग्नये इदं नमः ॐ सोमाय स्वाहा इदं सोमाय इदं नमः ॐ भूः स्वाहा इदं अग्नये इदं नमः ॐ भुवः स्वाहा इदं वायवे इदं नमः ॐ स्वः स्वाहा इदं सूर्याय इदं नमः ॐ सप्तस्वरातमारूढं प्रपञ्चं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् ॐ सूर्याय नमः ॐ रविये नमः ॐ भास्कराय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय स्वाहा इदं सूर्याय इदं नमः ॐ स्रां श्रीं स्रौं सः चन्द्राय स्वाहा इदं चन्द्राय इदं नमः ॐ क्रां क्रीं क्रौं सः भौम्याय स्वाहा इदं भौम्याय इदं नमः ॐ भ्रां प्रीं प्रौं सः बुद्धाय स्वाहा इदं बुद्धाय इदं नमः ॐ ह्रां ह्रीं ह्रौं सः बृहस्पतये स्वाहा इदं बृहस्पतये इदं नमः ॐ ध्रां त्रीं द्रौं सः शुक्राय स्वाहा इदं शुक्राय इदं नमः ॐ क्रां क्रीं क्रौं सः शनिश्चराय नमः इदं शनिश्चराय इदं नमः ॐ इन्द्राय नमः स्वाहा ॐ अग्नये नमः स्वाहा ॐ यमाय नमः स्वाहा ॐ नित्यये नमः स्वाहा ॐ वरुणाय नमः स्वाहा ॐ वायवे नमः स्वाहा ॐ सोमाय नमः स्वाहा ॐ ईशाय नमः स्वाहा ॐ ब्रह्मणे नमः स्वाहा ॐ श्रेष्ठाय नमः स्वाहा ॐ अग्नये नमः स्वाहा ॐ आत्मने नमः स्वाहा ॐ प्रजापतये स्वाहा प्रजापतये इदं नमः ॐ इन्द्राय स्वाहा इन्द्राय मेधनाग्नये नदं नमः ॐ अग्नये स्वाहा अग्नये इदं नमः ॐ सोमाय स्वाहा सोमाय इदं नमः
ॐ अदवृतकेता पर्वारितः मध्ये ऋतस्यः रेतारितप्रायश्चित् हत्याभूर्भुवः स्वाहा प्रजापतये इदन्नमः ॐ हम आकाशमने नमः पुष्पं समर्पयामि ॐ यं यजायत धूपम् आघ्रापयामि ॐ अगात्मने नमः दीपं दर्शयामि अमृतात्मने नमः ॐ अमृतात्मने नमः नैवेद्यं समर्पयामि ॐ सर्वात्मने नमः सर्वोपचारान् समर्पयामि अस्य श्री प्राण प्रतिष्ठापन महामन्त्रस्य महेश्वर ऋषियः छन्दांसि श्री शनीश्वर देवता शां बीजं स्वाहा श्रीं शक्तिः स्वाहा शों कीलकां स्वाहा अंगुष्ठाभ्यां नमः स्वाहा तर्जनीभ्यां नमः स्वाहा शों मध्यमाभ्यां नमः स्वाहा अनामिकाभ्यां नमः स्वाहा करतल वृष्टाभ्यां नमः स्वाहा हृदयाय नमः स्वाहा ॐ श्रीं शिरसे स्वाहा ॐ शों शिखायै वौष्यत स्वाहा ॐ शों नित्रत्राय वौष्यत स्वाहा ॐ भूर्भुवस्वः दिग्बन्धनः स्वाहा ॐ ध्यानम् ॐ शनीश्वराय शान्ताय सर्वभीष्टप्रदायिने शरण्यानवरणाय सर्वाय नमो नमः ॐ शां शीं शों यं रं लं वं शं लं क्षं हंसा ॐ इहैनागत्य सुखं चिरं तिष्ठन्तु स्वाहा ॐ सन्निध्यं कुरुध्यान्तु स्वाहा ॐ असुनीते पुनरस्मचक्षुः पुनः प्राणमिह नो देहि भोगम् चोपशेम सूर्यमुच्चरन्त मनुमते मृदयान स्वस्तिः अमृत वै प्राण अमृतमापः स्वाहा ॐ आवाहितो भव स्वाहा स्थाहितो भव स्वाहा सन्निधो भव स्वाहा स्नाहितो भव स्वाहा अवकुण्ठितो भव स्वाहा प्रसिद्ध प्रसिद्ध स्वाहा यद्देवो प्रतायतं स्वाहा प्रतिष्ठितां यः सन्निधं कुरु स्वाहा ॐ छायादेव्यै नमः स्वाहा छायादेव्यै नमः स्वाहा छायादेव्यै नमः स्वाहा छायादेव्यै नमः स्वाहा ॐ सूर्यदेव्यै नमः स्वाहा ॐ सूर्यदेव्यै नमः स्वाहा ॐ सूर्यदेव्यै नमः स्वाहा ॐ यमधर्मराज नमः स्वाहा ॐ यमधर्मराज नमः स्वाहा ॐ यमधर्मराज नमः स्वाहा ॐ प्रजापतये स्वाहा ॐ प्रजापतये स्वाहा ॐ प्रजापतये स्वाहा ॐ शन्नो देवी रविष्ठया आपो भवन्तु पीतये शन्यो रवि श्रवणन्तो नः स्वाहा ॐ शमग्निः करत्यतां समस्ति सूर्य शम्पातावत्यरूपः अवस्त्रितः स्वाहा ॐ निलञ्जनाय महाभासं रविपुत्रं महा यमाग्रजं छायामूर्तङ्गा सम्भूतं तमामि शनीश्वरं स्वाहा
शनीश्वर मंड छाया वृदन्ते मरदंड तज्जसौरिः पटांगिः ग्रहाजः स्वाहा ओम ब्रह्मणः क्रूर कर्म नील रश्चाद्यते कृष्ण धर्मानुज शांति प्रजापतये स्वाहा ओम कोणाय स्वाहा ओम शनीश्वराय स्वाहा ओम मंडाय स्वाहा ओम छाय हृदय मंडाय स्वाहा ओम मंड जनाय स्वाहा ओम सौरये स्वाहा ओम पटांगये स्वाहा ओम ग्रहनायकाय स्वाहा ओम अब्रह्मणाय स्वाहा ओम क्रूपधर्मिणे स्वाहा ओम नीलभ्रष्टनजाय स्वाहा ओम कृष्णाय स्वाहा ओम धर्मनुजाय स्वाहा ओम शांताय स्वाहा ओम शुष्कोदराय स्वाहा ओम वरप्रदाय स्वाहा ओम भूर्भुवस्व प्रजापतये स्वाहा ओम श्री महाविष्णवे स्वाहा विष्णवे परमात्मने इदं नमः ओम पार्श्वे देवेभ्यो नमः बलिं समर्पयामि ओम पार्श्वेष्देवेभ्यो नमः बलिं समर्पयामि ओम नयो निर्मल सर्वदेहेतं निर्वितं जातयचः नमो विशाल नेत्रेय शुक्षाधर भवायक स्वाहा ओम शनीश्वराय शिरसे नमः स्वाहा ओम क्लीं ऐं सः स्वाहा ओम शनीश्वराय नेत्रत्राय वौषत स्वाहा ओम नीलंजनाय नाभं महीरेष्टपुयसूर्यात्मकं भवानितं दीर्घसदापितं शनि माता वन्दितं स्वाहा स्वाहा ओम यश्च मे स्वाहा ओम प्रियं च मे स्वाहा ओम नुक्तं च मे स्वाहा ओम कामश्च मे स्वाहा ओम मनश्च मे स्वाहा ओम त्रुतिं च मे स्वाहा ओम सवितं च मे स्वाहा ओम सु च मे स्वाहा ओम प्रसुमे च क्षं च मे स्वाहा ओम जीवं च मे स्वाहा ओम दीर्घायुच्छमं स्वाहा ओम एतच्च मे ओम भूर्भुवस्वः శనిదేవుడి పూజ చేయడానికి శనివారం నాడు కొన్ని నియమాలను పాటించాలి. అలాగే పరమేశ్వరి ఆనంద నిలయం ఆశ్రమం ప్రతి సంవత్సరం ఎంతో ఘనంగా ఏర్పాటు చేస్తారు. శనిదేవుణ్ణి ప్రసన్నం చేసుకోవడానికి నల్లని వస్త్రంపై శని మంత్రాన్ని ఉంచి దానిని పూజించాలి. శనివారం నాడు నల్ల నువ్వులు, నూనె, నల్లని వస్త్రాలు, నల్లని శనగలు వంటి వాటిని దానం చేయాలి. సర్వం పూర్ణగుం స్వాహా ఓం శం శనిశ్చరాయ ఓం శన్నో దేవీ రవిష్టయ आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ओम शान्तिः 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 మీకు అందరికీ సప్రేమ నమస్కారం. చాలా సంతోషంగా ఉంది. ఇక్కడ పరమేశ్వరి ఆనంద నిలయాశ్రమం వారు ప్రతి సంవత్సరము లాగా ఈ సంవత్సరము కూడా శనిదేవుని పూజలు మరియు మహా హోమము ఏర్పాటు చేసి ఉన్నారు. మనకు అందరికీ చాలా మంచి అవకాశము దొరుకుతున్నది. ఇటువంటి గొప్ప పూజల్లో మహా హోమంలో పాల్గొనటానికి. ప్రేక్షకులారా, మీరు చూస్తున్నది
ఏర్పాటు చేశారు పరమేశ్వరి ఆనంద నిలయం ఆశ్రమం బుక్లీమా తమ వార్షిక శనిదేవ పూజ ఎంతో వైభవంగా ఏర్పాటు చేస్తారు. శని దేవుడికి ఎంతో భక్తి భావాలతో అంకితం చేశారు ఈ శనిదేవ పూజ. ప్రేక్షకులారా, మీరు ఈ కార్యక్రమాన్ని చూసి ఎంతో మెచ్చుకున్నారని ఆశిస్తూ ఇంతటితో మీ దగ్గర సెలవు తీసుకుని నమస్కారం. कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा सन्तं हृदयारविन्दे भवं भवानी सहितं नमामि. भवं भवानी सहितं नमामि. भवं भवानी सहितं नमामि. ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते. ॐ शं शनीश्वराय नमः. ॐ छायापुत्राय नमः. ॐ सूर्यपुत्राय नमः. कर्पूरमङ्गलनीराजनं समर्पयामि. नीराजनं तरणन्दनं सुदाचमन्यं समर्पयामि. शिष्य